सन्निधत्तां सदा कृति ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कमप्यात्यं गुरुं वन्दे कमलागृहमेधिनम्। कमप्याद्यं गुरुं वन्दे कमलागृहमेदिनम् कमप्याद्यं गुरुं वन्दे कमलागृहमेदिनम् प्रवक्ता छन्दसां वक्ता पञ्चगात्रस्य यः स्वयम्। प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयम् प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयम् सह धर्मचर्यं शौरेः सम्मन्त्र्य जगत्थिताम्। सह धर्मचरीं शौरेः सम्मन्त्रितजगद्दिताम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्दिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम्। अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम्। वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् यद्वेत्र शिखरस्पन्धे विश्वमेतद्व्यवस्थितम्। यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यस्य सारस्वतः स्रोतो वकुलामोदवासितम्। यस्य सारस्वतः स्रोतो वकुलामोदवासितम् यस्य सारस्वतः स्रोतो वकुलामोदवासितम् स्रोतो वकुला स्रोतो वकुलामोदवासिनम्। श्रोतो वकुलामोदवासितम् स्रोतो रवति श्रोतो श्रुतीनां विश्रमायालं शठार्यं तमुपास्महे। श्रुतीनां विश्रमायालं शठारिं तमुपास्महे श्रुतीनां विश्रमायालं शठारिं तमुपास्महे नादेन मुनिनाथेन भवेयं नातवानहम्। नातेन मुनिनातेन भवेयं नातवानहम् नाथेन मुनिनाथेन भवेयं नातवानहम् यस्य नैकमिकं तत्त्वं हस्तामलगतां कृतम्। यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् नमस्यां यरविन्दाक्षं नाथ भावे व्यवस्थितम्। नमस्यामरविन्दाक्षं नाथ भावे व्यवस्थितम् नमस्याम्यरविन्दाक्षं नाथ भावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेरवतारमिवापरम्। शुद्धसत्त्वमयं शौरेरवतारमिवापरम् शुद्धसत्त्वमयं शौरेरवतारमिवापरम्
अनुज्जितक्षमायोगम् अपुण्यजनपादकम् अनुज्जितक्षमायोगम् अपुण्यजनबाधकम् अनुज्जितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुल्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् निरस्तजिग्मः स्पर्शे यत्र कृष्णकृतादरः निरस्तजिह्मकस्पर्शे यत्र कृष्णः कृताधरः निरस्तजिह्मकस्पर्शे यत्र कृष्णः कृताधरः दयानिघ्नं यतेन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोरपूर्यत मनोरथः येन विश्वसृजो विष्णोरपूर्यत मनोरथः येन विश्वसृजो विष्णोरपूर्यत मनोरथः प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयदि यत्सूक्तिः स्वादेन पतिकां श्रुतिम् प्रसादयति यत्सूक्तिस्वादीनपतिकां श्रुतिम् प्रसादयति यत्सूक्तिस्वादीनपतिकां श्रुतिम् இதுவரையிலும் எத்தனானது இப்ப புதுசு उपवीथिनमूर्ध्वपुण्ड्रवन्तम् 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 त्रिजगत्पुण्यफलम् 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 त्रिदण्डहस्तम् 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 शरणागत सात्तवाहमीडे शरणागतशार्तवाहमीडे शरणागतशार्तवाहमीडे शिखया शेखरिणं पतिं यतीनाम् शिखया शेखरिणं पतिं यतीनाम् शिखया शेखरिणं पतिं यतीनाम् प्रथयन् विमतेषु तीक्ष्णभावम् प्रतयन् विमतेषु तीक्ष्णभावम् प्रतयन् विमतेषु तीक्ष्णभावम् प्रभुरस्मत् परिरक्षणे यतीन्द्रः प्रभुरस्मत् परिरक्षणे यदीन्द्रः प्रभुरस्मत् परिरक्षणे यदीन्द्रः अपृथक् अपृथक् अपृथक्
प्रतिपन्न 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 यन्मयत्वैः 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 ववृधे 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 पञ्चभिरायुधै पञ्चभिरायुधैर् मुरारेः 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 शमितोदय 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 शङ्करादिगर्व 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 स्वबला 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 दुद्धृत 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 यादवप्रकाशक यादवप्रकाशक यादवप्रकाशः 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 अवरोपितवान् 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 श्रुतेरपार्थान् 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 ननु रामावरज ननु रामावरज ननु रामावरज स एष भूयः स एष भूयः स एष भूयः अबहुश्रुत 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 सम्भवम् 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 श्रुतीनाम् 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 जरतीनामयतायत जरति नाम यथा यथ जरति नाम यथा यथ प्रचारम् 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 विनिवर्तयितुम् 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 यतीश्वरोक्तिः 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 विधतेथाः विदधेथाः विदधेथाः स्थिरनीति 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 पञ्जरस्थाः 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 अमुना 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 तपनादिशायी तपनातिशायी तपनातिशायी भूम्ना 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 यतिराजेन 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 निबद्ध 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 नायकश्रीः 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 महति महती महती गुरुपङ्क्ति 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 हारयष्टिः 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 विबुधानाम्
विबुधानां विबुधानां हृदयङ्गमा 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 विभाति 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 अलून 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 पक्षस्य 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 यतिक्षमाभृतो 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 विभाति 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 वंशे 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 हरितत्वमक्षतम् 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 यदुद्भवा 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 शुद्ध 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 सुवृत्त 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 शीतलाः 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 भवन्ति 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 मुक्तावली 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 भूषणं भुवः भूषणं भुवः भूषणं भुवः अनपाय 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 विष्णुपद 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 संशयं भजे संश्रयं भजे संश्रयं भजे कलया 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 कयापि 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 कलयाभ्यनुज्झितम् कलयाप्यनुज्झितं कलयाप्यनुज्झितम् अकलङ्ग अकलङ्घ अकलङ्घ योग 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 मजडाशयोदयम् मजडाशयोदयं मजडाशयोदयं व्यतिराज यतिराज यतिराज चन्द्र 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 मुपराग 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 दूरगम् दूरगं दूरगम् अभिगम्य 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 सम्यगनघा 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 सुमेधसो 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 यतिचक्रवर्ती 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 पदपद्म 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 पत्तनम् पत्तनं पत्तनं हरिभक्त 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 दास्य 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 रसिकाः परस्परम् रसिकास्परस्परं रसिकास्परस्परं क्रयविक्रयार्ह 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 दशया
दशया दशया समिन्धते समिन्दथे समिन्दथे परुषादिवाद परुषादिवाध परुषाधिवाध परिवाद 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 पैशुन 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 प्रभृति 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 प्रभूत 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 पतनीय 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 पंखिला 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 स्वधते स्वदथे स्वदथे ममाध्य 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 सुभगा शुभगा शुभगा सुभगा सरस्वती शुभगा सरस्वती सुभगा सरस्वती यतिराज कीर्ति यतिराजकीर्ति यतिराजकीर्ति कतकैर् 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 विशोधिता विशोदिता विशोदिता अनुकल्पभूत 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 मुरभेत्पदम् मुरबित्पदं मुरबित्पदं सताम् सतां सताम् अजहत् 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 त्रिवर्गम् त्रिवर्गं त्रिवर्गम् अपवर्ग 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 वैभवम् वैभवं वैभवं चलचित्त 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 वृत्ति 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 विनिवर्तनौषधम् विनिवर्तनौषधं विनिवर्तनौषधं शरणम् शरणं शरणं यतीन्द्र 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 शरणं वृणीमहे शरणं वृणीमहे शरणं वृणीमहे शरणं यतीन्द्र शरणं वृणीमहे शरणं यतीन्द्र शरणं वृणीमहे शरणं यतीन्द्र शरणं वृणीमहे स्वसितावधूत स्वसिधावधूत स्वसिधावधूत परवादी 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 वैभवाः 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 निगमान्तनीति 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 जलधे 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 तलस्पृशः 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 प्रतिपादयन्ति
प्रतिपादयन्ति प्रतिपादयन्ति गतिमापवर्गिकीम् गतिमापवर्गिकीं गतिमापवर्गिकीं यति सार्वभौम यति सार्वभौम पदसात्कृताशयाः पदसात्कृताशयाः We'll go to 11 again. Okay. Let me try the one line, two words together. उपवीतिनमूर्ध्व पुण्ड्रवन्तम् उपवीदिनमूर्ध्वपुण्ड्रवन्तम् उपवीदिनमूर्ध्वपुण्ड्रवन्तम् त्रिजगत्पुण्यफलम् त्रिजगत्पुण्यफलम् त्रिदण्डहस्तम् त्रिदण्डहस्तम् शरणागत सार्थवाहमीडे शार्धवाहमीढे शरणागत सार्थवाहमीडे शरणागतशार्धवाहमीडे शिखया शेखरिणम् शिखया शेखरिणम् पथिं यतीनाम् पतिं यतीनां प्रथयन् विमतेषु प्रथयन् विमतेषु तीक्ष्णभावम् तीक्ष्णभावम् प्रभुरस्मत् परिरक्षणे यतीन्द्रः परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्न यन्मयत्वैः ववृधे पञ्चभी आयुधैर्मुरारेः समितोधय शङ्करादिगर्वः स्वबलादुद्धृत यादवप्रकाशः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरज स एष भूयः
स एष भूयः स एष भूयः अबहुश्रुत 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 सम्भवं श्रुतीनाम् सम्भवं श्रुतीनाम् जरति नाम यथा यत जरति नाम यथा यथ प्रचारम् प्रचारं विनिवर्धयितुं यतीश्वरोक्तिः यतीश्वरोक्तिः विधतेताः विददेताः स्थिरनीतिपञ्जरस्थाः स्थिरनीतिपञ्जरस्थाः अमुना तपनादिशायि भूम्ना अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्चैः यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्ति महती गुरुपङ्क्ति हारयष्टिः हारयष्टिः विबुधानां हृदयङ्गमा विभाति हृदयङ्गमा विभाति जय जय श्री सुदर्शना जय जय श्री सुदर्शना मम्मी।